भागवतं प्रथमस्कन्ध अथ त्रयोदशोऽध्यायः सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाद्धास्तिनापुरं तया वाप्ता विवत्सितः यावतः कृतवान् प्रश्नान् छत्वा कौसारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युजुत्सुश्च सूतः सारोद्वतः पृथा गांधारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर्ज्ञाता यः सुसुतः स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् परिसंज्ञाभिवादनैः मुमुचुः प्रेम वास्पौघं विरहोत्कण्ठ्यकातरः राजा तमर्हयाञ्चक्रे कृतासनपरिग्रहं तं भुक्तवन्तं वृषान्तमाशीनं सुखमासने प्रसयावनतो राजा प्राह तेषां च श्रृण्वतां युधिष्ठिर उवाच अपि स्मरतः नो युष्मत् पक्षच्छायासमेधितान् विपद्गणाद् विषाज्ञादेर्मोचिता यत्समात्रिकः कया वृत्त्या वर्तितं वस् चरद्विहिच्छितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवत्तास्तीर्थभूत्वा स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि शान्तहस्तेन गदाभृता अपि नः सुहृदस्तात् बान्धवः कृष्णदेवतः दृष्ट्वा श्रुत्वा वा यदवः सपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नम्बप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात्सित् सत्कृतो देववत् सुखं भ्रातृज्योष्ठस्य श्रेयन्वृत् सर्वेषां प्रीतिमावहान् अभिभ्रदर्यमादण्डं यथावदघकारिषु यावदधारशूद्रत्वं सापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलद्धरं भ्रातृभिर्लोकपालाभिर्मुदे परयाश्रया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तद्धभिप्रेत्य धृतराष्ट्रमभासत राजन् निर्गमतां शीघ्रं पश्येदम्भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् कहिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमु तानिर्धनादिभिः पितृभ्रात्रे सुहृत्पुत्र हतास्ते विगतं वयः आत्मा च जरयाग्रस्तः परगेहमुपाससे अहो महि यशीजन्तुर्जीवितासायया भवान् भीमापवर्जितं पिण्ड मादत्ते गृहपालवत् अग्निर्निर्सिष्टो दत्तश्च गरोदारश्च दूषितः ऋतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषुः परैतान्निच्छतो जीर्णो जरया व्याससि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञातगतिर्जह्यात् स वै धीरः उदारितः यः स्वकात्परतो व्येह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथो दीचं दिशं जातु सैरज्ञातगतिर्भवान् इतोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेनानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा श्वेषु स्नेहपाशान्द्रणीं नो निश्चक्रामा भ्रात्रे सन्दर्शिताब्धा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी
हिमालयं नास्त्यदण्ड प्रहर्षं मनश्विनामीव सत्संप्रहारः। अजातशत्रुकृतमैत्रो हुताग्निर्विप्राणनत्वातिलगो भूमिरुक्मिः। गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सोवलिं च। तत्र सञ्जयमाशीनं प्रप्रच्छोद्विग्नमानसः। गावलग्ने क्व नस्तातो वृद्धो हीनश्च नेत्रयोः। अम्बा च हतपुत्रार्ता प्रत्यभ्यः क्व गतः सुहृत्। अपि मय्या कृतप्रज्ञे हत बन्धुः स भार्यया। आसं समानः समलं गङ्गायां दुःखितोपतत्। पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून्। अरक्षतां व्यसनतः प्रत्यवौ को गतावितः। सूत उवाच कृपया स्नेह वैक्लव्यात् सूतो विरहकर्षितः। आत्मेश्वरमचक्षाणो न प्रत्याहातिपीडितः। विम्रज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना। अजातशत्रुं प्रत्युचे प्रभुः पादावनुस्मरन्। संजय उवाच नाहं वेद व्यवसितं पितृर्वह कुलनन्दन। गन्धार्या वा महाबाहो मूषितोऽस्मि महात्मभिः। अथ जगाम भगवान् नारदः सह तुम्बुरुः। प्रत्युत्थायाभिवाद्याः सानुजोर्भ्यर्चयन्निव। युधिष्ठिर उवाच नाहं वेद गतिं पितृर्भगवान् को गतावितः। अम्बा वा हतपुत्रार्ता क गता च तपस्विनी। कर्णधारा इवापारे भगवान् पारदर्शकः। अत बभासे भगवान् नारदो मुनिसत्तमः। मा कञ्चन सुचौराजन् यदीश्वरवशं जगत्। लोकः सपाला यस्यैमे वहन्ति भलिमीषितुः। स संयुनक्ति भूतानि स एव वियुनक्ति च। यथा गावो नसी प्रोत्यस्तन्त्यां बद्धः स्वदामभिः। वाक्तन्त्यां नामभिर्वद्धा वहन्ति वलिमीषितुः। यथा कीडोपस्कराणां संयोग विगमाभिः। इच्छया क्रीडितुः सत्यां तथैवेशेच्छया नृणां। यन्मन्यसे ध्रुवं लोक मध्रुवं वा नोचोभयं। सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात्। तस्माज्य ह्यङ्ग्य वैक्लव्य मज्ञानाकृतमात्मनः। कथं त्वनाथः कृपणा वर्तैरंस्ते च मां विना। कालकर्म गुणाधीनो देहोऽयं पाञ्चभौतिकः। कथमन्यास्तु गोपायत् सर्वग्रस्तो यथा परम्। अहस्तानि सहस्तानामपदानि चतुष्पदां। फल्गुनी तत्र महतां जीवो जीवस्य जीवनम्। तदीदन् भगवान् राजन्नेक आत्मात्मना सदृक्। अन्तरोन्नन्तरो भाति पश्यः तं मायरुरुधा। सोऽयमद्य महाराज भगवान् भूतभावनः। कालरूपवतीर्णोष्या मभावाय सुरद्विषां। निष्पादितं देवकृत्य मवशेषं प्रतीक्षते। तावद् यूयमवैक्षब्धं भवेद् यावदिहेश्वरः। धृतराष्ट्रः सहभ्रात्रा गान्धार्या सभार्यया। दक्षिणेन हिमवत ऋषिणामाश्रमं गतः। श्रोतोभिः सप्तभिर्यावै सर्धूनि सप्तदा व्यधात्। सप्तानां प्रीतये नाना सप्त श्रोतः प्रचक्षते। स्नातानुसवनं तस्मिन् हुत्वा चाग्निन् यथाविधि। अध्वक्ष उपशान्तात्मा स आस्ते विगतैषणः। जिता सनो जितश्वासः प्रत्याहृत षडीन्द्रियः। हरिभावनयाधस्त रजसत्त्वतमोमलः। विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्युतं। ब्रह्मण्यात्मा नमाधारे घटाम्बरमिवाम्बरे। ध्वस्तमायागुणोदर्को निरुद्धकरणाशयः। निवर्तिताखिलाहार आस्ते स्थानुरिवाचलः। तस्यान्तरायो मैवावुः संन्यास्त्यखिलकर्मणः। स वा अद्यतनाद् राजन् परतः पञ्चमेऽहनि। कलेवरं हास्यति स्वं तच्च
भस्नी भविष्यति दज्यमानोऽग्निर्भिर्देहे पत्युः पत्नी सहोटजे बहिः स्थित्वा पतिं साध्वी तमग्निमनुवेक्षति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकयुतस्तस्माद् गन्ता तीर्थनिषेवकः इत्युक्ताथारुहत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे नैमिष्योप्याख्याने त्रयोदशोऽध्यायः।